ॐ अस्य आदित्यहृदयस्तोत्रस्यगस्त्य ऋषिः अनुष्टुप्छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मविद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः ॐ भूर्भुर्वश्वः तत्सवितुर्वरेण्यं भर्गोदेवर्ष्य धीमहि धियो यो नः प्रचोदयात् ॐ ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् देवतेश्च समागम्य उपगम्या ब्रविद राममगत्स्यो भगवांस्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वारिनवत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपं नित्यं क्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मकोह्ये स तेजस्वी रश्मिभावनः एष सुरगणान् लोकान् पाति गभस्थिभिः एष ब्रह्म च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः या सोमो यापां पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वहिनः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदशवः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकुंसुमान् किरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनासनः व्योमनात्थस्तमो भेदि ऋग्यजुसामपारगः धनवृष्टिरपां मित्रो आतपी आतपि मण्डलीमृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां दीपोऽविश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोस्तुते, ते नमः पूर्वाय गिराये पश्चिमाय द्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेशानाच्युतेशाय सुराय आदित्यवर्चसे भास्वते सर्वभक्षाय रुद्राय वपुषे नमः तमोध्नाय हिमध्नाय शत्रुघ्नाय मितात्मने कृतघ्नध्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोऽभिनिज्ञाय रुचये लोकसाक्षिणे नाशयत्ये स तमे स सृजति प्रभुः पायत्ये स तपत्ये स वर्षत्ये स गभस्थिभिः एष सुप्तेषु सुजागर्ति भूतेषु परिनिष्ठितः एष चेवाग्निहोत्रं च फलचेवाहोत देवाश क्रत क्रतुनाम क्रतूना यानी कृत्यानि लोकेसु सर्वेसु परम प्रभु येपत्सु कृत्रेसु कायेसु कीर्तयन पुरुष कश्चिन्नावसिदति राघव मेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्ता तदोगत्स्यो जगां स यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् आदित्यं प्रेक्ष्य जप्दं परं हर्षमवाप्तवान् त्रिराचम्या शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य ऋष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता ऋतस्तस्य वदे भवत् अथर्वदन्निरीक्ष्य रामं मुदितमनः परं निसिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्वरेति